प्रिय सुहृदः, इंटरफेस इति राष्ट्रीय कार्यक्रमाय सर्वेभ्यो युष्मभ्यं स्वागतम्। अद्य अस्माकं सौभाग्य विशेषात् अत्र विराजन्ते प्रथित यशसः वश्यवचसः विद्वद्वरेण्याः ज्ञानपीठादिभिः बहुभिः पुरस्कारैः सभाजिताः आचार्याः सत्यव्रतशास्त्री महोदयाः आचार्याः भवच्चरणकमलयोः प्रणामाः वितीर्यन्ते। प्रथमं तावत् एतद् श्रोतुमिच्छामः, भवतां पितृचरणाः प्रातस्मरणीयाः तत्र भवन्तः चारुदेवशास्त्री महोदयाः महान्तः वैयाकरणाः आसन्, तेषां निकटे एव भवद्भिः संस्कृताध्ययनम् आरब्धं किल? कथमासीत् अध्ययनं, कथं प्रवृत्तं, कीदृशः अनुभवः आसीदिति किञ्चिदिव। तत्र ते पाणिनिसूत्राणि प्रत्यहं व्याख्यान्ति स्म, यत्र कुत्रापि अहं तदा आसम्। तत्र तु केवलं बालक एव। कस्मिन् वयसि? मन्ये षड् वर्षः अहं स्यां, सप्तवर्षः वा, प्रातर्भ्रमणकाले वा, यत्र कुत्रापि यस्यां कस्यामपि परिस्थितौ यदा अहम् आसं, ते केवलं पाणिनिसूत्रव्याख्यामेव अकुर्वन्। तत्र स्मर च पाणिनिशास्त्रमिति ते साग्रहं मां प्रत्यपीपदन्। तत्र तेषां प्रियं वाक्यमासीत्, अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता। ओ, अष्टाध्यायी जगन्माता अमरकोशो जगत्पिता, तर्हि अष्टाध्यायी सर्वथा स्मर्तव्या, स्मृतौ स्थापयितव्या। वृद्धिरादिगुणैको गुणवृद्धिः इत्येवं कृत्वा अमरकोशसमरादिरादिवातरिषा विविधा स्वरा इति, यदि जगन्माता च जगत्पिता च उभयोरपि यदि शुश्रूषा परिचर्या क्रियते सम्यक्तया तर्हि शब्दशास्त्रं तु सर्वथा हस्तगतमेव भवेत् इति तत्र कश्चन सन्देहः सुलभतया आगच्छत्येव। तत्र अयं सन्देहः अस्ति, अयं जिज्ञासा, इयं जिज्ञासा अस्ति, अष्टाध्यायी पाठक्रम एव प्रवर्तितः आसीद् वा उत कौमुदी? अष्टाध्यायी, अष्टाध्यायी कार्यक्रम एव, अष्टाध्यायीकार्यक्रम एव, अष्टाध्यायी पाठक्रम एव पाठक्रम। तत्र कौमुदीपाठक्रमस्तु पश्चात्, तत्पश्चादेव तत्र शब्दसिद्धि माध्यमेन तस्य अपेक्षा, वस्तुतस्तु सूत्रव्याख्या अपेक्षिता भवति। प्रथमं यदा आरब्धं तदानीं वृद्धिरादयः, प्रथमं तु केवलं सूत्राणि कण्ठीकरणीयानि। ओ, अष्टाध्यायी सूत्राणि कण्ठस्थीकार्याणि, कण्ठस्थीकार्याणि इति तेषां भवितं निर्देशः। तत्र अर्थावबोधस्य तु कथैव विनोदेति तस्मिन् अल्पे वयसि, तथापि तत्र सर्वमपि स्मृतौ स्थापनीयं। यदि एवं भवति तर्हि कालेन तानि सूत्राणि स्वयमेव बुद्धिम् उपारोक्ष्यन्ति। अस्माकं संस्कृतौ इयमेव प्रणाली आसीत्, कण्ठस्थीकरणं प्रथमं कार्यम् पूर्वतने इदमेव इयमेव प्रणाली आसीत्, एतत् तामेव अनुसृत्य अस्माकम् अध्ययनं प्रावृतत्। किञ्च भवद्भिः अल्पे वयसि एव, नाम एकादशे वयसि कवितारचनं प्रारब्धम् इति श्रूयते, सत्यं किल? सत्यमेव, एकादशे द्वादशे वा वयसि? एकादशे एव, एकादशे सार्ध एकादश वयः यदा अहम् आसम्, तदा मम प्रथमकविता षड् ऋतुवर्णनम् इति शीर्षकेण, षड् ऋतुवर्णनम् इति जयपुरात् तदानीं प्रकाश्यमानायां संस्कृतरत्नाकर इति संज्ञायां पत्रिकायां प्रकाशिता अभूत्। तदीयाः सम्पादकाः पृथ्वीशः महामुपाध्यायः भट्टमथुरानाथशास्त्रिणः आसन्, तैः स्वकीयायां सम्पादकीयटिप्पण्यां मम कवितायाः शीर्षकस्य अधस्तात् मम वयसः उल्लेखः कृतः। इयं कविता द्वादशवर्षेण मेधाविना बालकेन रचिता इति। तर्हि सा कविता मम रचनाधर्मितायाः प्रथमं प्रमाणं, तत्र यत् प्रकाशितम् अभूत्,
इतः पूर्वमपि मया कदाचित् पद्यानि रचितानि अभविष्यन् परन्तु न प्रकाशितानि तेषां इदं तत्र रेकार्ड् अपि नास्ति तत्र मया पितृचरणा कथयन्ति स्म यत् अहं यत्र कुत्रापि गच्छामि स्म तदा पद्यैरेव तदीयं वृत्तान्तम् अहम् उपवर्णयामि स्म एवं कदाचित् वयं स्वग्रामे गताः तत्र ग्रीष्मकालः आसीत् तदानीं तु नलकूपादिकं नासीत् केवलं कूपादेव जलम् उद्धृत्य आनीयते स्म अहं जलोद्धरणाय तैः प्रेषितः मार्गे कश्चन कोलाहलः श्रुतः तद्वशात् अहं बालसुलभकौतूहलवशात् अहं तत्र कञ्चित् कालं चतः तेन विलम्बः सञ्जातः यदा अहं गृहं प्राप्तः तर्हि पितृचरणः अपृच्छन् कुतस्ते विलम्बः तदा मया उक्तं प्रतूल्यां महान् लोकसम्मर्दः आसीत् अतस्तात् जातो महान् मे विलम्बः अतस्तात् जातो महान् मे विलम्बः छन्दोमयी वाक् छन्दोमयी वाक् एवञ्च सहजतया प्रवृत्तिः जाता सहजतया प्रवृत्तिः जाता न केनापि उपनीताः भवन्तः तत्र अस्माकं कुटुम्बे काव्यरचनायाः परम्परैव नासीत् पितृचरणस्य वैयाकरणाय तत्र अतः तेषां प्रवृत्तिः व्याकरणशास्त्र अध्ययने अध्यापने वा अतः काव्यरचनायां तु नैव परन्तु तत्र एकं रहस्यं तैः उद्घाटितमासीत् यदा मया साहित्य अकादमी पुरस्कारः लब्धः तदा कस्मिन् वयसि पुरस्कारः लब्धः तत्र सप्त त्रयोविंशतिवर्षः अहम् आसम् तदानीं पितृचरणाः अपि तत्र आसन् भवति साकम् एवं पितृचरणः तत्र एकः अभिनन्दनसमारोहः कस्मिन्चित् दिल्लीविश्वविद्यालये सम्बद्धे महाविद्यालये आयोजितः तत्र पितृचरणैः रहस्यमेकम् उद्घाटितं तद् रहस्यं तावदवधि मयापि न ज्ञातमासीत् किमिति तत्र तद् रहस्यमिदमासीत् यत् यदा अहं गर्भस्थः एव आसम् तत्र अस्माकं तत्र कुटुम्बेषु एकाचन परम्परा भवति यदा माता गर्भवती भवति तदा कस्यापि धर्मग्रन्थस्य तया स्वयं पठनं क्रियते अथवा श्रवणं क्रियते तत्र भगवद्गीतायाः वा भवतु भागवतस्य वा भवतु रामायणस्य वा भवतु तर्हि पितृचरणे उक्तं मया सम्पूर्णमपि रामायणं वाल्मीकिरामायणं मत् मातृपादेभ्यः श्रावितं तु मत्पा मातृपादास्तु तु तेषां तु अक्षरज्ञानमपि नासीत् तत् परन्तु केवलं श्रवणकुहरयोः तत्र वाल्मीकिपद्यानि प्रविष्टानि अतः प्रविष्टमेव तर्हि तद्वशादेव कदाचित् मम काव्यरचनायां प्रवृत्तिः पठन् द्विजो वाग्ऋषभत्वमीयात् इति पठन् द्विषु वाग्ऋषभत्वमीयात् तर्हि तत्र यः पठन् पाठमात्रेणापि वाग्ऋषभत्वं गन्तुमिच्छति तर्हि मातृचरणे तत् श्रुतं गर्भस्थेन मयापि तद् वाल्मीकिरामायणं श्रुतं स्याद्वा अतः एव तत् श्रुतमेव स्यादिति नास्ति श्रुतमेव तत्र तत्र तद्वशादेव काव्यरचनायां मम प्रवृत्तिः तत् तदनन्तरं पुनः महाकाव्यानि अनेकानि रचितानि खण्डकाव्यानि रचितानि प्रबन्धकाव्यं रचितं पत्रकाव्यं नाम भागद्वयात्मकं प्रकाशितं मम तत्र संहत्य दिने दिने याति मदीय जीवितम् इति डायरी अपि भवति डायरी तत्र कथं रुचिः जाता वस्तुतस्तु संस्कृतभाषायां संस्कृतसाहित्ये ततः पर्यन्तम् एवं नासीत् किल नासीत् किल तत्र मम इयं प्रवृत्तिः यत् यादृशेषु रचनाप्रकारेषु संस्कृतभाषया रचना न जाता अथवा जातापि तत्र तावन्मात्रया न जाता यावन्मात्रया भवितव्यमासीत् तर्हि
तत्र आत्मानम् अहं प्रवर्तयामि, तत्र पत्रकाव्यं संस्कृत वाङ्मये नास्ति, एवमेव आत्मकथापि नास्ति, मया तु आत्मकथापि रचना रचिता। सत्यं भवितव्यानां द्वाराणि भवन्ति सर्वत्र, किन्तु तत्र भवताम् आत्मकथना रचनायाः प्रागेव स्वामी तपोवनमिति श्रूयते, ईश्वरदर्शनमिति, ईश्वरदर्शनमिति मया तत्र उल्लेखोऽपि कृतः, परन्तु न येन केनापि अयं विषयः प्रतिपादितः वयं, यत् एक आत्मकथा, परन्तु स ग्रन्थः तेनापि न दृष्टः आसीत् येन वृत्तपदं मह्यं प्रतिपादितं, न च मयापि तद् दृष्टमासीत्, अथवा तेन अत्र विषये न किञ्चिदपि निश्चयेन वक्तुं शक्यते, तत्र कीदृशी वा रचना सा प्राकाश्यं गता न वा गता, अथवा केवलं पाण्डुरूपी रूपेणापि अस्ति वा न वा, न ज्ञातमासीत्। अत एव अहं तु एवं तर्कयामि, यदि आत्मकथा रचितापि स्यात् सा तु मन्ये न तावद् विशालरूपेण, न मम तु तत्र त्रिभिखण्डैः तृतीयखण्डः सम्प्रति मुद्रणयन्त्रस्थः, खण्डद्वयं प्रकाशितं, तत्र संहत्य यत् प्रकाशितं तद्विषये कथयामि। तत्र सार्धषट्शत पृष्ठात्मकं तद्भागद्वयं, तृतीयमपि मन्ये तावत् पृष्ठात्मकमेव भवेत्, एवं संहत्य भागत्रये सहस्रं पृष्ठानि भविष्यन्ति, सुदीर्घकले वरेयं, महा आत्मकथाग्रन्थः, महान् आत्मकथाग्रन्थः। सत्यं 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 संस्कृतवाङ्ग भवद्भिः दण्डिनः स्मार्यन्ते, दण्डी महोदयाः आचार्याः, दण्डिमहाभागाः स्मार्यन्ते, नैसर्गिकी च प्रतिभा, श्रुतं च बहु निर्मलम्, अमन्दश्च अभियोगस्याः, प्रतिभावन्तः श्रीमन्तः तत्र भवन्तः, किन्तु महान् प्रयत्नः तत्र अधुनापि विधीयमानः अस्ति संस्कृतस्य रक्षणे, ग्रन्थानां रचने, तत्र महान् अनुग्रहः एव, अस्माकम् अनुग्रहः, भवन्तः यथा कर्म कुर्वन्ति यथा महता उत्साहेन अधुनापि बहूनि कर्माणि क्रियमाणानि सन्ति किल। एवं तत्र सम्प्रति एकस्यां महत्यां योजनायाम् अहम् आत्मानं प्रवर्तयामि, प्रोजेक्ट् इति, प्रोजेक्ट् इति यदुच्यते इति आङ्ग्ल्यां, तत् तदस्ति रामायणं, आग्नेयदेशेषु रामायणमिति, आग्नेयशब्द एव तत्र प्रयुज्यते, दक्षिणपूर्व इत्यस्य आग्नेयशब्दः थाय् भाषायां लाओ भाषायां च प्रयोगो भवतरति, तत्र अत एव मया तद् स्वकीये काव्ये अयमेव शब्दः प्रयुक्तः, रामकीर्तिमहाकाव्ये अन्यत्र एक थाय्देशविलासमिति, थाय्देशविलासमिति मम खण्डकाव्यं, तत्र आग्नेयदिङ्मण्डलमौलिभूतो, आग्नेयदिङ्मण्डलमौलिभूतो देशोति रम्यो भुवि थैलण्डः, भुवि थैलण्डः, सत्यं सत्यं, अकृष्टपक्षं खलु यत्र सस्यं रम्यास्तथा शाद्वलभूमिभागाः, मन्दं प्रवान्तश्च यदीय वाताः आगन्तुकानां रमयन्ति चेतः, पुनः एकवारं, अस्तेशिया देशे अस्तेशिया नामनि सुप्रसिद्धे द्वीपे विशालेति विशालकीर्तिः, आग्नेयदिङ्मण्डलमौलिभूतो देशोत रम्यो भुवि थैलण्डः, श्यामेति नामाति पुराणमस्य ख्यातं पुराणादिषु, पुराणेषु पूर्वं श्यामदेशेषु अस्माकं श्याम इति श्यामदेश अस्माकमपि देशेषु श्यामदेश एव, महाभारतस्य श्यामदेशस्य उल्लेखः, एवं वा, एवं भारतस्य विषये, भारतस्य यदा तत्र कौरवैः पाण्डवैश्च सैन्यसङ्ग्रहः कृतः, तर्हि श्यामदेशीयेन महाराजेन स्वीयं सैन्यं कौरवपक्षतः प्रेषितम्, तत्र एवं तत्र उल्लेखः, तत्र श्यामदेश ख्यातं पुराणादिषु, तत्र अस्तेशियादि नामनि, तत्र सस्वरं यदि गायामि, अस्तेशिया नामनि सुप्रसिद्धे द्वीपे विशालेति विशालकीर्तिः, आग्नेयदिङ्मण्डलमौलिभूतो देशोति रम्यो भुवि थैलण्डः,
श्यामेति नामात् पुराणमस्य ख्यातं पुराणादिषु यद्विहाय थायीति जात्यद्धुषितत्वहेतोर्यन्थाईलण्डं कमयन्ताईलण्डं कथयन्ति लोकान् तत् पुनः वाचयामि श्यामेति नामात् पुराणमस्य ख्यातं पुराणादिषु यद्विहाय थायीति जात्यद्धुषितत्वहेतोर्यन्ताईलण्डं कथयन्ति लोकान् राजा प्रजारञ्जनमादधानः राजा प्रकृतिरञ्जनादिति राजा प्रकृतिरञ्जनः राजा प्रजारञ्जनमादधानः अधुना सर्वात्मना बुद्धवच प्रमाणः अतुल्यतेजः पदवीं दधानः प्रशास्त्रियं भूमिबलाभिधानः अधुना अत्र प्रश्नेच्छा अस्ति भवता महाकाव्ये विशिष्य श्रीरामकीर्ति महाकाव्ये बहुत्र महाकविसूक्तानि तथैव लिखितानि यथा आज्ञागुरूणां ह्यविचारणीया महाजनो येन गतः स पन्थाः एकत्र सौन्दर्यदिदृक्ष एव किम् एवं सङ्कल्पं कृत्वा एवं क्रियते वा एवमेव आगच्छति तत्र एवं तथा तत्र सूत्रे मणिगणा एव यथा भवति एवं ते पूर्वतनः सूक्तयः तत्र सङ्कृतिता भवन्ति स्वत एव पर्वतान् निर्धरो यथा स्वत एव तानि सूक्तिपदानि तत्र स्वतः प्रस्फुरन्ति तत्र एवं तत्र मय्यराब हनुमतोः परस्परेण सङ्घर्षो वर्णितः सत्यं तत्र तत्र एवं तत्र मय्यराबः महिरावणः इति संस्कृते सः हनुमन्तम् एवमाह यत् अपि हि तत् मम त्वया सह द्वन्द्वयुद्धं मम कृते अपयशकारणं भविष्यति सत्यं पातालराजेन विशालता पातालराजेन दिगः पातालराजेन दिगन्तराल विश्रान्तिमद्विश्रुतकीर्तिभाजा पातालराजेन दिगन्तराल विश्रान्तिमद्विश्रुतकीर्तिभाजा कपिर्नियुद्धे हत इत्ययं मे कालिदासः मा भूत्परि तत्र मा भूत्परिवादन नवावतारः इति कालिदासपङ्क्तेः अत्र संयोजनं एव स्वतः एव एवञ्च स्वर्णसुगन्धसंयोग एव सत्यं तथा सङ्घटितमिदं यत् तस्य शोभां वर्धयति सत्यं सत्यं नवनवोन्मेषशालिन्या सरसया कवीनां दृशा निर्वर्ण्य बहूनि काव्यानि लिखितानि न केवलं तत् बहुभिः वैपश्चित्यादिशदृशा अपि विषयजातं निर्वर्ण्य ग्रन्थजातं प्रणीतमस्ति बहवो ग्रन्थाः तत्र रामायण ई लिङ्ग्विस्टिक् स्टडि तत्रापि रामायणमेव तत्र अस्मिन् मार्गे कथं रुचिः जाता केन आचार्येण तत्र उपनयनं कृतं वा नहि विमर्श रामायणे प्रभाव एव रामायणप्रभावः यद् रामायणं मत्पितचरणैः मातृपादेभ्यः श्रावितं तस्यैव अयं प्रभावः एव तत्र रामायणे स्वतः मम प्रवृत्तिः न केवलं मम दुहितिरपि तत् तयापि बाल तुलसीरामायणम् अधिकृत्य प्रवृत्तं शोधकार्यं कृतं तुलसी रामायणे प्रकृतिचित्रणम् इति विषयमधिकृत्यपि पि एच् डि उपाधिर्लब्धा तर्हि तत्र एवं तावत् परम्परानुप्राप्तमिदं रामायणं प्रति अस्माकम् आसक्तिः मम पितृचरणैरपि एकः ग्रन्थः प्रणीतः तत्र एवं श्रीरामचरितामृतमिति संस्कृतभाषायां संस्कृतं केवलं रामायणस्य सूक्तयः तत्र सङ्ग्रथिताः हिन्द्याचिव्याख्याताः तेषां नियमः आसीत् ते प्रतिदिनं प्रातः भ्रमणाय ते गच्छन्ति स्म तत्र तेषां केचन सुहृदनाः तान् परिवार्य तिष्ठन्ति स्म आचार्यपादाः किञ्चित् भवन्तः श्रावयन्तु अस्तु तावत् श्रीरामायणात् अहम् एकं पद्यं व्याख्यामि तर्हि एकं पद्यं तत् अश्रावयन् तत् पद्यं च व्याख्यान् एवं कृत्वा क्रमशः तत्र
मन्ये सहस्रं पद्यानि तैः व्याख्यातानि तत्र यावन्ति पद्यानि तावन्ति दिनान्यपि तर्हि एवं तावत् कश्चन क्रमः प्रवृत्तः तानि सर्वाणि पद्यानि सङ्गृह्य तैः पुस्तकरूपेण प्रकाशितानि तत्र राष्ट्रियसंस्कृतसंस्थानेन सग्रन्थः रामचरितामृतम् इति सग्रन्थः प्रकाशितः न केवलम् इदं ममापि तावत् तत्र केनापि तत् राजस्थानीयेन संस्कृतकविना श्रीरामचरिताब्धिरत्नम् इति चतुर्दश सर्गात्मकं महाकाव्यं चित्रकाव्यं प्रणीतमासीत् तस्य काव्यस्य आङ्ग्लभाषया मया अनुवादः कृतः तत्रापि रामायणम् एवं वा सर्वत्र रामायणमयं रामायणमेव रामायणमयं सम्प्रति या बृहती योजना मया अङ्गीकृता यस् तत्रापि रामायणमयं अधिकृत्य अहं सम्प्रति कार्यरतः यानि देवान् दिशं श्राम्यामि तत्र यानि तदपि रामायणमधिकृत्यैव तत्र आग्नेयदेशीयरामायणमिति प्रत्येकं देशमधिकृत्य एकग्रन्थप्रणयनम् यथा थाय्देशः थाय्देशम् अधिकृत्य थाय्देशे रामायणमिति तत्र प्रत्येकं देशे तत्र रामायणमिति रामगाथायाः रामकथायाः नाम नास्ति तत्र थाय्देशे रामकथायाः नाम अस्ति रामकियन् इति रामकियन् रामकीर्तिरिति एवञ्च कम्बोडियादेशे तत्र रामकेर् इति रामकीर्ति तदपि रामकीर्तिरिति शब्दस्यैव परिवर्तितरूपम् लाओस् देशे फ्रलक् फ्रलाम् इति फ्रलक् फ्रलाम् हा फ्रलक् फ्र फ्र इति वरशब्दस्य परिवर्तितुं रूपं वर लक् प्रथमं लक् इति लक्षण लक्ष्मणः लक्ष्मणः सारि वर फ्रलक् फ्रराम् ओ प्र फ्रलक् फ्रराम् एवञ्च तत्र ब्रह्मदेशे लक्ष्मणार्यः रामार्यश्च इति तत्र वरशब्दः प्रयुक्ते यथा अस्माकं श्री इत्युक्ते श्रीराम इति एवं तत्र न हि कश्च तत्रत्यदेशीयः आग्नेयभूमण्डलीयः कश्चिदपि जनः राम इति तत्र विना आदरात्मकशब्दे न प्रयुङ्क्ते केवलं रामशब्दं तत्र फ्ररामः इति फ्र इति वरशब्दस्यैव परिवर्तितं रूपं तत्र भवति आङ्ग्लभाषया यदुच्यते सिन्कोपेशन् इति उपधालोप इति उपधालोपतेन व र इत्यत्र वकारे यः अकारः तस्य लोपः भवति तद् लोपेन वृ इति शब्दः वकारस्य फकाररूपेण उच्चार्यते तत्र फ्रशब्द इति फ्रशब्द इति भवति फ्र इति वर इति श्रीरामः इति न तु रामः तावती भक्तिः रामः श्रीरामः केवलं श्रीरामः ये नाम देवयोनयः सन्ति येषां प्रति अस्माकं देवत्वभावः तेषां नाम्नः संज्ञायाः पूर्वमेव फ्रशब्दप्रयोगः नान्येषां हनुमदादेरपि न केवलं हनुमान् इति उच्चार्यते सुग्रीव इत्येव उच्चार्यते न तु तत्र फ्रशब्दप्रयोगः श्रीहनुमान् इति नास्ति नास्ति तर्हि एतादृशः तेषाम् आदरविशेषः भवतां ग्रन्थेषु शीर्षकाणि बहु रुचिकराणि जनप्रियाणि तथापि अथापि अस्माकं परम्परायाः स्वीकृतानि यथा चरन् वै मधु विन्दति किल तत्र इदं जातं यत् यदा मया ग्रन्थोऽयं प्रेरितः हङ्गरी कितनी दूर कितनी पास वैदिकीपरम्परा किल यद्दूरे यद्वन्तिके यद्दूरे तद्वन्तिके तत् एवं तत्र श्रुतिप्रभावः एव तत्र यदा चरन् वै मधुविन्दति चरन् वै मधुविन्दति तत् हिन्दीभाषया प्रणीतव्यं ग्रन्थः हिन्दीभाषया तर्हि मम केचन सुहृज्जनाः माम् अचकथन् यत् कथं तत्र हिन्दीभाषा ग्रन्थस्य कृते भवद्भिः संस्कृतभाषायां शीर्षकं दत्तमिति मया उक्तं श्रुतिवाक्यमिदं श्रुतिरेव अस्माकं प्रमाणम् यत्र यत्र अस्मात् श्रुतिवाक्यात् अन्यत् रुचिकरं वा उपयोगि वा इति नाम न उपलब्धुं शक्यम् अतः तदेव मया यथा तथं गृहीतं पुनः तदन् तदधस्तात् हिन्दीशीर्षकमपि मैं चलता गया मधु मिलता गया मधु इति किं ज्ञानरूपं मधु
भवतां ग्रन्थेषु अन्यतमः भवति संस्कृत राइटिंग्स ऑफ यूरोपियंस वैदेशिकैः विवस्चितभिः महान् कार्य विशेषः कृतः संस्कृतस्य रक्षणे पोषणे च किन्तु बहवः भारतीयाः अधुनातनाः मन्यन्ते तैः अस्माकं परम्परायाः रक्षणं न क्रियते मण्डनं न क्रियते खण्डनमेव क्रियते इति तत्र को वा अभिप्रायः भवतां नैव अहं तु एवं पश्यामि अस्माभिः सर्वथा आदरबुद्ध्यैव सर्वत्र प्रवर्तितव्यं ते नाम महान्तः ऋषयः अहं तु न केवलं ऋषि कल्पः इति कथयामि ऋषयः इत्येव यथा वराहचार्यैः वराहमिहिराचार्यैः उच्यते म्लेच्छास्तु यवनाः पूज्याः तेषु शास्त्रं प्रतिष्ठितं शास्त्रं प्रतिष्ठितं तर्हि तत्र तैः अस्माकं ये ग्रन्थाः ते सम्यक् अधीताः गहनतया अधीताः तत्र यावज्जीवं तैः तत्र कृतप्रयासः तदध्ययने तद्रहस्य उद्घाटने च तादृशं तेषां पाण्डित्यं तत् पाण्डित्यं वयं नमस्कुर्मः ते वन्दनीयाः अस्माकं सर्वेषामपि तर्हि तादृशी मम मतिः न तु एवं कदाचित् चिन्तनीयं कि तैः दुर्भावनया प्रवृत्तम् अस्माकं शास्त्राणि दुर्व्याख्या विषमूर्छितानि कृतानि तत्र मल्लिनाथेन यथा उक्तं सत्यम् अधुना भवद्भिः एवं पश्चात् दृश्यते चेत् जीवनं कथमासीत् यदि एवं तत्र इदमेव एकं पद्यम् अत्र दातुमिच्छामि तत्र पुनः मया मम स्मृतिपथम् उपागतं गृभितेन वाल्मीकीयरामायणस्य आङ्ग्लभाषया अनुवादः कृतः तदेतत् प्रकाशं तत्र तेन यदा असौ तत्र वाराणस्यां राजकीयसंस्कृतमहाविद्यालये परांशुपालः तत् प्रिन्सिपल् आसीत् तदा तत्रस्थेन तया अस्य रामायणस्य आङ्ग्लभाषया अनुवादः कृतः तस्य भवनस्य राजकीयभवनस्य बहिरेव तत्र एकम् उद्यानमस्ति तत्र प्राङ्गणे तावत् एकं शलपट्टकं तत्र उपविश्य अपराह्णे सायङ्कालं यावत् तेन अनुवादकार्यमिदं कृतं तत्र तेन पद्यमेकं रचितं तदेव अत्र श्रावयितुमिच्छामि तर्हि कथं पदशय्या तत्र तमसा तटकोकिलेन यत् चरितं कूजितमूर्जितं हरेः तमसा तटकोकिलेन यच्चरितं कूजितमूर्जितं हरेः तदिहैव निषीदता सुखम् निषीदता इति तृतीयान्तप्रयोगः तदिहैव निषीदता सुखं निषीदता तत्र शिलापट्टके तत्र रेड् सेण्ड् स्टोन् इत्यनेन निर्मिते इति तस्मिन् शिलापट्टके प्रतिदिनम् उपविश्य तत्र रामायणेन सह तादात्म्यं संस्थाप्य तद् रामायणं तेन तदन्य केवलम् अन्तं चरणं श्रावयामि तदिहैव निषीदता सुखं गृभितेनात्मगिराप्यगीयत तत्र तमसा तटकोकिलेन यच्चरितं कूजितम् ऊर्जितं हरेः तदिहैव निषीदता सुखं गृभितेनात्मगिराप्यगीयत कालांशः जातः किन्तु अन्ते एकः प्रश्नः यदि विधात्रा इदमेव भवदीयं जीवनं पुनः दीयते कथं वा भवन्तः तत्र चरितुम् इच्छेयुः इति इदमेव जीवनं पुनः दीयते विधात्रा अरे सत्यव्रत आगच्छतु अहं दास्यामि पुनः एकवारम् इदमेव जीवनं जीवतु इति वदति चेत् तत्र अहं भगवदनुग्रहम् इमं मन्ये यदि पुनर्जीवनं मया लभ्यते तदपि मानुषञ्जन्म दुर्लभं मानुषञ्जन्म इति यदि मम तादृशानि पुण्यानि यैः पुनः मम
मादृशं जीवनं भवति मया मादृशं मया मानुषं जन्म लभ्यते तर्हि पुनः संस्कृतवाङ्मयस्य परिचर्यायाम् आत्मानं सर्वथा समर्पयितुम् इच्छामि यथा भरतादीनां तत्र अहं तु एवम् आत्मनो विषयामि विषये तत्र प्रायशः चर्चयामि तत्र सरस्वती समाराधनैकव्रतः सत्यव्रतः इति सत्यं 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 नाम ज्ञानमेव सत्यं ज्ञानमनन्तं ब्रह्म इति श्रुतिः न यथा भरद्वाजेन उक्तं यत्ते चतुर्थमायुर्दद्यां किमेनेन कुर्या इति इन्द्रः भरद्वाजः कथयति ब्रह्मचर्यमेव इनेन चरेयं चरेयं महान् प्रमोदः महान् अनुग्रहः धन्याः वयं धन्याः त्रिधन्याः वयं